नमस्सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 24 पाठः। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। रघुवंशस्य 12 सर्गस्य अन्तिमान् 10 श्लोकान् आदौ पठामि। राघवो रथमप्राप्तां तामाशां च सुरद्विषाम् अर्धचन्द्रमुखैर्बाणैः चिच्छेद कदलीसुखम् अमोघं सन्दधे चास्मै धनुष्येकधनुर्धरः ब्राह्ममस्त्रं प्रियाशोकशल्यनिष्कर्षणौषधम् तद्व्योम्नि शतधा भिन्नं ददृशे दीप्तिमन्मुखम् वपुर्महोरगस्येव करालफलमण्डलम् तेन मन्त्रप्रयुक्तेन निमेषार्धादपातयत् स रावणशिरः पङ्क्तिम् अज्ञातव्रणवेदनाम् बालार्कप्रतिमेवाप्सु वीचिभिन्नापतिष्यतः रराजरक्षः कायस्य कण्ठच्छेदपरम्परा मरुतां पश्यतां तस्य शिरांसि पतितान्यपि मनोनातिविशश्वास पुनः सन्धानशङ्किनाम् अथ मदगुरुपक्षैर्लोकपालद्विपानाम् अनुगतमलिवृन्दैर्गण्डभित्तिर्विहाय उपनतमणिबन्धे मूर्ध्नि पौलस्य शत्रोः सुरभिसुरविमुक्तं पुष्पवर्षं पपात यन्ता हरेः सपति संहृतकार्मुकर्जम् आपृच्छ राघवमनुष्ठितदेवकार्यम् नामाङ्करावणशराङ्कितकेतुयष्टिम् ऊर्ध्वं रथं हरिसहस्रयुजं निनाय रघुपतिरपि जातवेदो विशुद्धां प्रगृह्य प्रियां प्रियसुहृदि विभीषणे सङ्गमय्य श्रियं वैरिणः रविसुतसहितेन तेनानुयातः स सौमित्रिणा भुजविजितविमानरत्नाधिरूढः प्रथस्थे पुरीम्। रघुवंशस्य 12 सर्गस्य इदानीं पठ्यमानेषु श्लोकेषु रामरावणयोः युद्धस्य वर्णनं क्रियमाणम् अस्ति। अद्य अग्रे सरामः। अद्य अग्रे विद्यमानान् 5 श्लोकान् पठामः। तत्र रावणस्य मृत्युः जातः इति कालिदासेन रमणीयरूपेण विस्तरेण वर्णितम् अस्ति। पश्यामः। रघुवंशस्य 12 सर्गस्य 97तमः श्लोकः। अमोघं सन्दधे चास्मै धनुष्येकधनुर्धरः ब्राह्ममस्त्रं प्रियाशोकशल्यनिष्कर्षणौषधम्। इदानीं रावणस्य वधः भवेत् इति हेतुना रामेण ब्रह्मास्त्रं निष्कासितम् इति अस्य श्लोकस्य आशयः वर्तते। अमोघं सन्दधे च अस्मै धनुषि एकधनुर्धरः ब्राह्मम् अस्त्रं प्रियाशोकशल्यनिष्कर्षण औषधम्। सम्पूर्णरूपेण समासः अस्ति। किं क्रियापदं सन्दधे संहितवान् समधरत् ही हेल्ड आउट इति अर्थः। धा इति धातोः लिट् लकारस्य प्रथमपुरुषस्य एकवचनं सम इति उपसर्गः अस्ति। कः सन्दधे एकधनुर्धरः अत्र अस्ति। धनुषि एकधनुर्धरः। एकधनुर्धरः इत्यत्र एकश्च असौ धनुर्धरश्च कर्मधारय समासः अस्ति। एकः इत्युक्ते एकमेवाद्वितीयः धनुर्धरः इत्युक्ते योद्धा धनुः धरति नो चेत् धनुः धारयति सः। अत्र व्याकरणरूपेण धनुषः धरः धनुर्धरः इति व्युत्पत्तिः दीयते। सो एकमेवाद्वितीयः धनुर्धरः इत्युक्ते रामः समधरत् सः ब्रह्मास्त्रं धृतवान् इति आशयः अस्ति। सः एव विषयः अग्रे उच्यते। धनुर्धरः रामः किं सन्दधे ब्राह्मम् अस्त्रम्। श्लोके विद्यमानाः प्रायेण अन्ये सर्वेपि शब्दाः तस्य अस्त्रस्य वर्णनं कुर्वन्ति। अमोघं प्रियाशोकशल्यनिष्कर्षणौषधं ब्राह्मं च इदम् अस्त्रम् एकधनुर्धरः सन्दधे। अतः किं सन्दधे ब्राह्मम् अस्त्रं सन्दधे ब्रह्मास्त्रम् इति अर्थः। ब्राह्मम् इत्युक्ते ब्रह्मणः इदं
ब्रह्मदेवेन दत्तम् अस्ति, तस्मात् प्राप्तम् अस्ति। अस्त्रम् इत्युक्ते आयुधं, सः धृतवान्। कुत्र धृतवान्? धनुषि। धनुषि एक धनुर्धरः, तस्य चापः आसीत्, तस्य धनुः आसीत्, तस्मिन् धनुषि सः ब्रह्मास्त्रम् इत्याख्यं शरं तत्र धृतवान्। किमर्थं सः संदधे? अस्मै, एकः एव शब्दः वर्तते, अमोघं संदधे च अस्मै। इदम् इति शब्दस्य पुल्लिङ्गस्य चतुर्थी एकवचनम् अस्ति। अस्मै इत्युक्ते रावणाय, नो चेत् रावणस्य हननाय इति अर्थः। रावणं हन्तुम् इति अत्र आशयः अस्ति। कर्मकारकस्य चतुर्थी विभक्तिः अस्मै इत्युक्ते रावणाय इत्युक्ते रावणं हन्तुं रामः धनुषि ब्रह्मास्त्रम् अस्थापयत्। अतः कः अन्वयः भवति? एकधनुर्धरः अस्मै धनुषि ब्राह्मम् अस्त्रं संदधे। इदानीं कीदृशम् अस्त्रम्? इतोपि शब्दद्वयं तस्य अस्त्रस्य विशेषणरूपेण उक्तं। कः प्रथमः शब्दः? अमोघम्। कीदृशम् इदं ब्राह्मम् अस्त्रम्? अमोघम्। मोघः इत्युक्ते निरर्थकः, निष्प्रयोजनः, निष्फलः। अमोघः न मोघः। तादृशः बाणः यः निष्प्रयोजनः न भवति, निष्फलः न भवति, तस्य फलम् अवश्यं लप्स्यते एव। तादृशम् अस्त्रं ब्रह्मणा दत्तमस्ति, तादृशं ब्रह्मास्त्रं रामः धनुषि अधारयत् इति आशयः। अमोघं ब्राह्मम् अस्त्रं सः संदधे। The next word is also the visheshana of astra, परंतु संपूर्ण भिन्न रूपेण भिन्नः विषयः तत्र कालिदासेन उक्तः अस्ति। इतोपि कीदृशमिदं ब्राह्मम् अस्त्रं? प्रिया शोकशल्य निष्कर्षण औषधम्। प्रिया इत्युक्ते सीता, प्रीणाति सा प्रिया सीता। शोकः इत्युक्ते दुःखम्। प्रिया शोकः, प्रियायाः शोकः, नो चेत् प्रिया विरहस्य शोकः, उभयथा भवितुमर्हति। प्रियायाः शोकः इत्युक्ते सीतायाः मनसि शोकः वर्तते, सः प्रियायाः विरहस्य शोकः इति रामस्य मनसि शोकः विद्यते, सः उभयथा प्रिया शोक इति शब्दः सिद्ध्यति, तस्य प्रयोगः कर्तुं शक्यते। सः प्रिया शोकः एव शल्यम्। अतः रामस्य मनसि एकमेव दुःखं किम् आसीत्? प्रियायाः विरहः। तदेव दुःखं प्रियस्य विरहः इति सीतायाः मनसि आसीत्। अतः प्रियाशोकः इत्येव शल्यम्। शल्यम् इति शब्दस्य बहवः अर्थाः सन्ति। क्लेशः इति अस्ति, शोकः दुःखम्। अतः अस्य समासस्य भिन्नप्रकारेण अपि तत्र विग्रहं कर्तुं शक्नुमः। प्रियाशोकः एव शल्यम्, नो चेत् प्रियाशोकनिर्मितं शल्यम् इति प्रियाशोकशल्यं। तस्य इत्युक्ते प्रियाशोकशल्यस्य निष्कर्षणं, निष्कासनं, निवारणं, निस्सारणं। प्रियाशोकशल्यस्य यद् निष्कासनं करणीयं, तद् निष्कासनं कथं करणीयं? तस्य किम् औषधम् इति चेत् इदम् अस्त्रम्। अतः प्रियाशोकशल्यस्य निष्कर्षणं, तत्प्रियाशोकशल्य निष्कर्षणं, तस्य निष्कर्षणस्य औषधं, तत्प्रियाशोकशल्य निष्कर्षण औषधम्। ब्रह्मास्त्रेण रावणस्य वधः अवश्यं भविष्यति इत्युक्ते सीतया सह रामस्य मेलनम् अवश्यं भविष्यति इत्युक्ते सीतायाः उत रामस्य शोकस्य नाशकारी औषधम्। There is a typing mistake over here. नाशकारी नपुंसकलिंगे, नाशकारी औषधम् इत्येव इदम् अस्त्रम् अस्ति। अतः अस्त्रस्य विशेषणं त्रिभिः शब्दैः कृतं। प्रथमं तु तस्य अस्त्रस्य नाम, नो चेत् कस्मात् प्राप्तम् इति ब्राह्मम् अस्त्रम्। द्वितीयं तस्य अस्त्रस्य फलम् अवश्यं लभ्यते इति अमोघम् अस्त्रम्। तृतीयं तद् अस्त्रं प्रियया सह मेलनस्य, नो चेत् प्रियाविरहस्य शोकस्य नाशस्य औषधम् एव अस्ति इति प्रियाशोकशल्य निष्कर्षण औषधम् इति अस्त्रम्।
इति अस्मिन् श्लोके ब्रह्मास्त्रस्य वर्णनं कृतं वर्तते। अन्वयं पश्यामः। एकदधनुर्धरः तस्मै अमोघं प्रियाशोकशल्यनिष्कर्षणौषधं ब्राह्मम् अस्त्रं धनुषि संदधे। तस्मै इत्युक्ते तस्य कृते, रावणस्य कृते इति अर्थः अस्ति। अर्थः एकमेवाद्वितीयः रामः रावणं हन्तुं यत् कदापि निष्प्रयोजनं न भवति, यत् च सीतायाः दुःखस्य औषधम् एव अस्ति, इत्युक्ते सीतायाः दुःखस्य निवारणस्य औषधस्वरूपम् अस्ति, तद् ब्रह्मास्त्रं सः रामः चापे समस्थापयत्। पुस्तके दत्तः अर्थः, रामः रावणवधाय कृतनिश्चयः सन् सीताशोकनिवारकं ब्रह्मास्त्रं प्रायुङ्क्त इति। रघुवंशस्य 12 सर्गस्य 98तमः श्लोकः। तद्व्योम्नि शतधा भिन्नं ददृशे दीप्तिमन्मुखं वपुर्महोरगस्येव करालफणमण्डलम्। इदानीं रामेण तद् ब्रह्मास्त्रं क्षिप्तम्। तद् ब्रह्मास्त्रम् आकाशमार्गेण रावणं प्रति गच्छत् अस्ति। इदानीं रावणस्य सकाशे न प्राप्तं, तादृशं गच्छत् तद् अस्त्रं व्योम्नि इत्युक्ते आकाशे कीदृशम् अदृश्यत इत्यस्य वर्णनम् अत्र अस्मिन् श्लोके कृतम् अस्ति। तद् व्योम्नि शतधा भिन्नं ददृशे दीप्तिमन्मुखं वपुः महोरगस्य इव करालफणमण्डलम्। किं क्रियापदं? ददृशे। दृश इति धातोः लिट् लकारस्य कर्मणि प्रयोगे प्रथमपुरुष एकवचनं, कर्तरि प्रयोगे ददर्श इति भवति, कर्मणि प्रयोगे ददृशे, इट् वास् सीन्, अदृश्यत। केन दृष्टम् इति विषयः नास्ति, सर्वैः दृष्टं। किं दृष्टम् इति तत्र मुख्यः विषयः, अतः कर्मणि प्रयोगः कृतः अस्ति। किं ददृशे? तद्। तद् ददृशे। तद् इत्युक्ते ब्रह्मास्त्रं, ब्राह्मम् अस्त्रं। कर्मणि प्रयोगः अथ प्रथमायां तद् ददृशे इत्युक्ते ब्राह्मम् अस्त्रं ददृशे। कीदृशं ददृशे? हाउ डिड पीपल सी दैट ब्रह्मास्त्र? शतधा भिन्नम्। शतधा इत्युक्ते शतं भागाः सन्ति, शतं प्रकाराः सन्ति, 100-fold. So that single astra which came out of Rama's dhanush was seen being divided into hundreds of different parts. धा इति तद्धित प्रत्ययः शतधा बहुप्रकारैः बहुभागेषु भिन्नम् इत्युक्ते प्रसृतम्, expanded. So that single astra expanded into almost 100 folds of its size. Shatadha bhinnam, shataihi prakaraihi prasrutam, expanding in hundreds of parts. See the imagination. Ramena kshiptam brahmastram shate bhageshu prasrutam adrishyata. It got expanded into multiple parts. Punah kidrusham idam astram. So everything is now the description of astra in this particular shloka. Punah kidrusham astram दीप्तिमन् मुखम. तस्य मुखम इत्युक्ते तस्य अग्रभागः बहु प्रकाशमान आसीत्, कान्तिमान आसीत्। तस्य मुखम दीप्तिमत् आसीत्। नपुंसकलिङ्गे अस्ति, अतः दीप्तिमत्। अग्रभागः इति वक्तुम् इच्छामश्चेत् दीप्तिमान् अग्रभागः इति पुल्लिङ्गे प्रयोगः। अतः कीदृशं तद् ब्रह्मास्त्रं? दीप्तिमन्मुखं। दीप्ति इत्युक्ते प्रकाशः, क्तिन् प्रत्ययान्त शब्दः, मुखम् इत्युक्ते अग्रभागः। ब्रह्मास्त्रस्य अग्रभागः प्रज्वलितः, प्रकाशितः, दीप्तिमान् आसीत्. See the power of these words. Those of you who have seen that Ramayana serial many years ago, that particular picture gets visualized, it appears in front of the eyes. This is the power of words that Kalidasa has used over here. So ब्रह्मास्त्रस्य अग्रभागः प्रज्वलितः, प्रकाशितः, दीप्तिमान् आसीत्। ततश्च
तद् ब्रह्मास्त्रं शते भागेषु बहुप्रकारैः इति अर्थः. 100 is not a particular number. बहुभिः प्रकारैः प्रसृतम् अदृश्यत. कुत्र अदृश्यत? व्योम्नि, आकाशे. व्योमन् इति नकारान्त नपुंसकलिंग शब्दः, तस्य सप्तमी एकवचनं व्योम्नि. तद् व्योम्नि दीप्तिमन्मुखं शतधा भिन्नं ददृशे. And now comes a very beautiful upama. Katham dadrishe vapurmahoragasya karala phanamandalam. Imagine the Sheshanaga opening his hundreds or thousands of hoods and going in one direction. How would that Sheshanaga appear with all its thousands of hoods completely opened up and probably fire coming out of its mouth? Exactly like that the Brahmastra was seen. Look at the Upama. Mahoragasya karala phanamandalam vapuhu iva. Mahoragaha. Mahan cha asau uragaha. Uragaha ityukte sarpaha. Mahan ityukte shresthaha. Mahoragaha ityukte shresthaha sarpaha. Now there cannot be any other sarpa greater than the one on which Vishnu sleeps. Ataha shresthaha sarpaha ityukte शेषनागः यस्य सहस्रम मुखाः आसन् तादृशः शेषनागः महोरगः तस्य महोरगस्य वपुः तस्य शरीरं वपुस् इति सकारान्त शब्दः वपुः गात्रं वपुः संहननं शरीरं वर्ष्म विग्रहः इति अमरकोशे निर्देशः वर्तते कीदृशम् इदं वपुः so that vapu that body has a head containing 1000 heads. So Karala Phana Mandalam. Kramena Pashyamaha. Karala Phanaha. Karalam ityukte unnatam bhishanam. So there are both different meanings. Raised as well as looking extremely dangerous. Unnatam bhishanam ityukte karalam. Phanaha ityukte the hood of the stick. Sarpa phata. अतः करालाः इत्युक्ते उन्नताः भीषणाः च फणाः the snake whose hoods were raised up in the sky and they were appearing horrible, they were appearing frightening. So karalaha phanaha tadrishanam karala phananam mandalam. Mandalam ityukte samuhah. एकः एव फणः अस्ति चेत् तादृशः भयानकः प्रायेण न दृश्येत परन्तु सहस्रं फणाः सन्ति अतः तेषां समूहः इति उच्यते कराल फणानां मण्डलम् and everything has to be connected with that vapuhu therefore bahuvrihi samas karala phananam mandalam yasya no chet karala phananam mandalam yasmin karala ityukte bhishanam phana ityukte sarpaphata भीषणाः सर्पफटाः तासां सर्वासां समूहः मण्डलं यत्र विद्यते तत् करालफणमण्डलम् इति शेषस्य शरीरं तत् शरीरं यथा दृश्येत. The sharira is compared to the body of Brahmastra and the 1000 heads are compared to the Agrabhaga which is emitting light and is seen in 1000 parts. So tat vapuhu ityukte karala phana mandalam vapuhu yatha drishyate tathaiva brahmastram tatra sarvaihi adrishyata. Sheshasya sahasram phanaha santi te sarve utthapitaha chet. If they are all raised शेषस्य शरीरं कथं दृश्येत तथैव ब्रह्मास्त्रम् अपि अदृश्यत. अतः किमुच्यते आकाशे विद्यमानं व्योम्नि विद्यमानं ब्रह्मास्त्रं सहस्रभुजायुक्तस्य शेषस्य शरीरसदृशम् अदृश्यत. उपमालङ्कारः अस्ति. इस् अ सिम्पल् उपमा ओवर् हियर्. किम् उपमानं शेषस्य शरीरम् इति उपमानम्. उपमेयं किं ब्रह्मास्त्रम्. सामान्य धर्मः शतधा भिन्नत्वम् इति सामान्य धर्मः. उपमावाचक शब्दः वपुर्महोरगस्य इव इव इति उपमावाचक शब्दः अस्ति. अनेन प्रकारेण अस्मिन् श्लोके कालिदासेन केवलं वर्णनं कृतम् अस्ति. And these kinds of shloka where there is no storyline but is just the description are actually more beautiful shlokas in a kavya.
Story anybody can tell. Constructing shlokas like this shows out the pratibha of Kavi. And therefore, in Mahakavya, there are shlokas after shlokas describing just the nature. So, for example, right in the next sarga, in the 13th sarga, there is no storyline. All the story in the 13th sarga is that Rama travels from Lanka to Ayodhya in the Pushpaka Vimana. And throughout the sarga, the only thing that Kalidasa describes is what all things he sees from the Vimana down on earth. So full of all beautiful description of nature. These are the shlokas that actually elevate the quality of a Mahakavya. Pashyamah Anvayah Shatadha Bhinnam Deeptimanmukham Tad Ityukte Brahmastram Vyomni Mahoragasya Karala Phana Mandalam Vapuhu Iva Dadrishe शताधिकेषु भागेषु प्रसारितं तथा च यस्य अग्रभागः प्रज्वलितः आसीत् तादृशं ब्रह्मास्त्रम् आकाशे शेषनागस्य भीषणैः फणैः सह विद्यमानं शरीरसदृशम् एव अदृश्यत। पुस्तके दत्तः अर्थः रावणवधाय रामेण प्रयुक्तं ब्रह्मास्त्रं गगने प्रसृतं महोज्ज्वलं च सत् महाहेः महा अहिः अहिः इत्युक्ते सर्पः तस्य षष्ठी एकवचनं महाहेः वपुः इव दृश्यते स्म इति। रघुवंशस्य 12 सर्गस्य 99तमः श्लोकः। तेन मन्त्रप्रयुक्तेन निमेषार्धादपातयत् स रावणशिरः पङ्क्तिम् अज्ञातव्रणवेदनाम्। इदानीम् अत्र अस्मिन् श्लोके ब्रह्मास्त्रस्य आघातेन रावणस्य मृत्युः भवति। मृत्युः भवति इत्युक्ते तस्य सर्वाणि अपि शिरांसि भूमौ पतन्ति इति अत्र आशयः वर्तते। तेन मन्त्रप्रयुक्तेन निमेषार्धाद् अपातयत्। Easy to understand. सः रावणशिरः पङ्क्तिम् अज्ञात व्रणवेदनाम्। किं क्रियापदम्? अपातयत्। भूमौ समस्थापयत् निजन्तमस्ति। मेड टू फॉल डाउन। पत इत्युक्ते टू फॉल डाउन पतति, परन्तु शिरांसि स्वयमेव न पतितानि, ब्रह्मास्त्रेण पातितानि। अतः पत इत्यस्मात् णिच् प्रत्यये कृते तस्य लङ्लकारस्य रूपमस्ति अपातयत्। सः इत्युक्ते रामः। रामः अपातयत्। किम् अपातयत्? रावणशिरः पङ्क्तिम्। एकमेव शिरः नासीत्, 10 शिरांसि आसन्। अतः रावणशिरसां पङ्क्तिः। रावणशिरः पङ्क्तिः, रावणशिरांसि इत्युक्ते रावणस्य शिरांसि, रावणस्य मस्तकानि, तेषां पङ्क्तिः, तेषाम् आवली सम्पूर्णरूपेण भूमौ न्यपतत्। अतः रामः रावणस्य 10 अपि शिरांसि भूमौ न्यपातयत्। कथं न्यपातयत्? मन्त्रप्रयुक्तेन तेन। तेन इत्युक्ते ब्रह्मास्त्रेण, मन्त्रप्रयुक्तेन। तत्र मन्त्रः रामेण स्थापितः अस्ति। मन्त्रः इत्युक्ते सः शब्दसमूहः यत्र काचित् शक्तिः विद्यते। शक्ति अन्विताः शब्दाः इत्युक्ते मन्त्रः। प्रयुक्तः इत्युक्ते आयोजितः। मन्त्रम् उक्त्वा तत्र मन्त्रस्य शक्तिं स्थापयित्वा रामेण प्रयुक्तः, रामेण क्षिप्तः आसीत्। रामः मन्त्रान् उक्त्वा ब्रह्मास्त्रं न्यक्षिपत्, येन रावणस्य शिरांसि भूमौ अपतन् इति आशयः। सः तेन मन्त्रप्रयुक्तेन रावणशिरः पङ्क्तिम् अपातयत्। कथम् अपातयत्? कियान् समयः तत्र तस्य पातनार्थम् आवश्यकः? निमेषार्धात्, विदिन् अ मिनिट्। प्रथमा तत्पुरुष समासः अस्ति अर्धं निमेषस्य, हाफ अ मिनिट्, क्षणार्धेन। वस्तुतः निमेषार्धेन इति भवेत्। तृतीयायाः अर्थे कथञ्चित् पञ्चमी अत्र प्रयुक्ता अस्ति। निमेषार्धात् अपातयत्। अतः अन्वयः कः? सः रावणशिरः पङ्क्तिम्
निमेषार्धात् अपातयत्। इदानीम् एकः अन्तिमः शब्दः अज्ञातव्रणवेदना. See how beautifully Kalidasa describes. How is this Shiraf Pankti described? Adnyatavranvedana. That Shiraf Pankti, the 10 Mastakas, did not feel literally any pain when they were cut off from the body. You have this experience when you go for taking an injection or a vaccine. If that needle remains in the body for more than a moment, you start getting the pain. But if it's a good nurse, if it's a good doctor, in a nimeshartha, within a moment, they can insert the needle and bring it back. And sometimes you don't even feel the pain of that needle. That's exactly what is being described over here. Adnyata Vranavedanam. The whole thing happened so swiftly, so super fast, that the shiras, the heads, did not feel any pain whatsoever. कीदृशी रावण शिरः पंक्तिः अज्ञात व्रणवेदना शिरः पंक्तिः. अज्ञातम न अज्ञातम इति अज्ञातम, व्रणः इत्युक्ते अरुः, क्षतिः, तस्य वेदना, तस्य अनुभवः, किंचित् तत्र व्रणः जातः, some kind of incision has happened, तस्य अनुभवः अपि अज्ञातः आसीत्. तस्य व्रणस्य वेदना अज्ञाता आसीत्. कस्याः अज्ञाता व्रणवेदना? शिरः पंक्तेः. अतः अज्ञाता व्रणवेदना यस्याः सा अज्ञात व्रणवेदना शिरः पंक्तिः. व्रणस्य किंचिदपि अनुभवः तत्र न अभवत्. रामस्य बाणेन रावणस्य शिरांसि शरीरात् यथा वेगेन पृथक् अभवन्, यत् तानि इत्युक्ते तानि शिरांसि कामपि वेदनां नैव अन्वभवन्. अतः अज्ञात व्रणवेदनां शिरः पंक्तिं रामः अपातयत् इति वर्णनं कालिदासेन कृतमस्ति. अन्वयः: सः तेन मन्त्रप्रयुक्तेन निमेषार्धात् अज्ञातव्रणवेदनां रावणशिरः पंक्तिम् अपातयत्. रामः मन्त्रोच्चारैः प्रेषितेन ब्रह्मास्त्रेण क्षणार्धेन एव रावणस्य 10 अपि शिरांसि रावणं वेदनाम् अदत्त्वा एव भूमौ पातयामास. पुस्तके दत्तः अर्थः: रामः ब्रह्मास्त्रेण निमेषार्धेन हनन व्यथा शून्यं यथा तथा रावण शिरः पंक्तिं पातयामास इति. रघुवंशस्य 12 सर्गस्य 100तमः श्लोकः. बालार्कप्रतिमेवाप्सु वीचिभिन्ना पतिष्यतः रराजरक्षकायस्य कण्ठच्छेदपरम्परा. इदानीं रावणस्य शिरांसि कथं पतन्ति तस्य वर्णनम् अत्र कृतमस्ति. Purely descriptive shloka beautifully describes how the falling heads of Ravana were appearing. बाल अर्क प्रतिमा इव अप्सु वीची भिन्ना पतिष्यतः रराज रक्षकायस्य कंठ छेद परंपरा. किं क्रियापदम? रराज, अशोभत, अराजत इति अर्थः. ब्यूटिफुली शाइनिंग. राज इति धातुः दीप्तौ, टू ग्लो इति अर्थः अस्ति. लिट् लकारे प्रथम पुरुष एकवचनं रराज. दे वर परफेक्टली शाइनिंग इति अर्थः. कः रराज? नो चेत् का रराज? कंठच्छेद परंपरा. परंपरा इत्युक्ते पंक्तिः, छेद इत्युक्ते खण्डः, विभागः. कंठानां छेदः, कंठः इत्युक्ते गलः, कंठानां छेदः, द विभाग, द पार्ट्स मेड ऑफ द कंठ इत्युक्ते कुत्र ब्रह्मास्त्रेण विभागः कृतः, कंठे विभागः कृतः. द हेड फेल डाउन, द बॉडी रिमेन्ड एज इट इज, अतः कंठे तादृशः छेदः कृतः अस्ति.
कंठस्य छेदनं कृतमस्ति, अतः कंठानां छेदाः, छिन्नाः कंठाः, कंठविभागाः. So imagine 10 different heads, each has a kantha filled with blood at the bottom end. तादृशी कंठानां पंक्तिः, कंठच्छेद परंपरा अशोभत. It was beautifully seen, arranged, ordered. रामेण रावणस्य 10 अपि शिरांसि छिन्नानि, तेषां कंठानां पंक्तिः व्यराजत. कस्य कंठच्छेदाः? रक्षकायस्य. रक्षः इत्युक्ते राक्षसः, रक्षस इति सकारान्त नपुंसकलिङ्गशब्दः अस्ति. तस्य कायः शरीरं, रक्षसः कायः रक्षकायः. रक्षकायस्य कंठच्छेदाः, शरीरस्य कंठविभागाः कृताः सन्ति. इत्युक्ते कंठे शरीरस्य विभागः कृतः आसीत्, मस्तकाः शरीरात् कंठच्छेदेन पृथक् कृताः आसन्. अतः रक्षकायस्य कंठच्छेदाः, तेषां कंठच्छेदानां परंपरा कंठच्छेद परंपरा. Now obviously you should be able to predict over here, कंठच्छेद परंपरा is asamartha samasa. Why asamartha samasa? रक्षकायस्य परंपरा नास्ति. परंपरा इत्युक्ते पंक्तिः. There were not 10 shariras. There were only one full body over there. रक्षकायस्य कंठच्छेदाः, तेषां कंठच्छेदानां परंपरा. So रक्षकायस्य इति शब्दः कंठच्छेद परंपरा इति संपूर्णेन समस्तपदेन नान्वेति, अपितु केवलं कंठच्छेदः इत्यनेन सह एव अन्वेति, कंठच्छेद परंपरा इत्यनेन सह न. परन्तु रक्षकायस्य कंठच्छेद परंपरा इति उच्यते, अतः अयम् असमर्थ समासः. अतः कंठच्छेद परंपरा रराज. कस्य कंठच्छेदः? रक्षकायस्य कंठच्छेदः, तस्य परंपरा रराज. रक्षकायस्य इति षष्ठी विभक्तौ अस्ति. अन्यः अपि कश्चन एकः शब्दः षष्ठी विभक्तौ. कीदृशस्य रक्षकायस्य? पतिशतः. The body was falling down. Only one body. So एकवचनं. रक्षकायः पतिष्यन्. लृट् लकारस्य शत्रु प्रत्ययन्तम् अस्ति. So typically shatru and shanach are used for lat lakara. But there is a sutra which also allows shatru and shanach to be used for the lrut lakara. So just like the way you say patan, patantau, patantaha, you will say patishan, patishantau, patishantaha. Same rules, tables are also same, parantu arthaha bhinnah asti. Patan asti ityukte it is falling down. पतिष्यन् अस्ति इत्युक्ते अग्रे इदानीम् अचिराद झटिति एव पतिष्यति. So now the heads have been cut off, the body will soon fall down. So patishyatah, achirat patishyati. कंठच्छेदनेन तस्य कंठविरहितः कायः, कंठविरहितं शरीरम् अचिराद एव भूमौ पतिष्यति. अतः पतिष्यत् इति शत्रु प्रत्ययान्त रूपं लृट् लकारस्य शत्रु प्रत्ययः अत्र कृतः अस्ति. तस्य षष्ठी एकवचनं पतिष्यतः रक्षकायस्य कंठच्छेद परंपरा रराज इति अत्र सामान्यः अर्थः वर्तते. And then Kalidasa gives a beautiful upama. Katham raraja? How did that sequence of 10 heads full of blood around them, because the heads have been cut from the body, ata sarvatra tatra raktam vartate, tadrishaha mastakanam samuhaha katham drishyate sma? Apsu vichi bhinna balarka pratima iva. Imagine a rising sun. Why rising sun? Because it is blood red in color. Rising sun, and see its reflection in a sea, in an ocean, in a lake where there are tarangas, where there are tides. Even though there is only one reflection, because of the tides, that reflection gets divided into multiple copies, and you see multiple copies of that blood red sun in that ocean.
Exactly in the same way, multiple copies of those blood red heads were seen falling down on the land in sequence. Apsu vichi bhinna balarka pratima iva. Apsu ityukte jale. अप इति पकारान्त स्त्रीलिंग शब्दः जलम इत्यस्मिन् अर्थे केवलं बहुवचने प्रयुज्यते. अस्य शब्दस्य एकवचने द्विवचने रूपाणि न भवन्ति. सो अप्सु इत्युक्ते जले, वीचिः इत्युक्ते तरङ्गः, वीचि भङ्गस्तरङ्गः, उर्मिर्वा. सो वीचिः इत्युक्ते वेव्स्, तरङ्गः. भिन्नाः, वीचि भिन्नाः, भिन्नाः इत्युक्ते पृथक् कृताः. एकमेव तत्र प्रतिबिम्बम् अस्ति, परन्तु वीचिभिः इत्युक्ते तरङ्गैः तत् पृथक् कृतं वर्तते. वीचिभिः भिन्ना, वीचि भिन्ना जले विद्यमानैः तरङ्गैः पृथक् कृता. पृथक् कृता का? बालार्क प्रतिमा. बालार्कस्य प्रतिमा. एकः एव सूर्यः अस्ति. देयर इज अ टाइपिंग मिस्टेक. आई शुडंट यूज बहुवचनम् ओवर हियर. बालार्कस्य, बालार्क इत्युक्ते प्रातःकालिकः सूर्यः. प्रातःकालिकः सौम्यः सूर्यः. अतः जले विद्यमानैः तरङ्गैः प्रातःकालस्य सूर्यस्य अनेकानि प्रतिबिम्बानि क्रमेण स्थापितानि दृश्यन्ते. तेषां रक्तवर्णीय प्रतिबिम्बानाम् आवली यथा दृश्यते तथैव रावणस्य पततां दशानाम् अपि शिरसाम् आवली अदृश्यत. The sequence of blood red reflections of the sun is compared to that of blood red heads of Ravana. अतः अत्र उपमालंकारः अस्ति, लुप्तोपमा अस्ति. You don't see all four of the entities. So किम् उपमानं? बालार्क परंपरा, सूर्यस्य प्रतिबिम्बानाम् आवली इति उपमानमस्ति. कंठच्छेद परंपरा, छिन्नानां मस्तकानां पंक्तिः इति उपमेयमस्ति. उभयोर्मध्ये विद्यमानः समानधर्मः कः? गोलाकारत्वं, नो चेत् रक्तवर्णीयत्वं. सः समानधर्मः अत्र श्लोके कुत्रापि उक्तः न वर्तते. अतः अत्र एकः अंशः, उपमा अलङ्कारस्य ये चत्वारः अंशाः सन्ति तत्र विद्यमानः एकः अंशः अत्र अनुपस्थितः वर्तते, न दृश्यते. उपमावाचकः शब्दः इव इति अस्ति एव. बालार्क प्रतिमा इव अप्सु. अतः अत्र चतुर्भ्यः त्रयः शब्दाः दृश्यन्ते. एकः समानधर्मः न वर्तते. अयं लुप्तोपमालङ्कारः अस्ति. अन्वयं पश्यामः. पतिष्यतः रक्षकायस्य कंठच्छेद परंपरा अप्सु वीचि भिन्ना बालार्क प्रतिमा इव रराज. अचिराद एव यद् भूमौ पतिष्यति तादृशस्य रावण शरीरस्य छिन्नानां कंठानां पंक्तिः जले प्रातःकालिक सूर्यस्य प्रतिबिम्बानां पंक्ति सदृशी एव अदृश्यत. पुस्तके दत्तः अर्थः. रामेण ब्रह्मास्त्रेण छिन्ना रावणस्य शिरस्संस्थान व्रणपंक्तिः तरंगिते जले नानादृश्यमानम् उदयकालीन सूर्य प्रतिबिंबम् अनुकृतवती. So the heads were not falling in water. There is no direct relation of Ravana getting killed with water. सूर्यस्य प्रतिबिम्बाः यथा जले दृश्यन्ते तथैव अत्र रावणस्य शिरांसि यानि पतन्ति आसन् तानि सर्वाणि अदृश्यन्त इति आशयः वर्तते. So there is one small grammatical mistake in this particular statement in the book. Udaya Kalina. There is no word called Kalina in Sanskrit. In Siddhanta Kaumudi, Bhattoji Dikshita explicitly says कथं कालिन इति शब्दः प्रयुज्यते इति प्रश्नः तत्र तेन पृच्छते. तस्य उत्तरमपि सः ददाति. प्रमादः एव अयम्. The kalina word requires a kha pratyay attached to the word kala, but that kha pratyaya is not possible in this particular context. अतः कालिन इति शब्दः यद्यपि भाषायां कुत्रचित् प्रयुक्तः दृश्यते तथापि सः व्याकरणरूपेण असाधुः अस्ति. अतः कालिक इति अस्माभिः वक्तव्यं. प्रातः
कालिक सूर्यस्य प्रतिबिम्बानां पंक्तिसदृशी एव अदृश्यत। रघुवंशस्य 12 सर्गस्य 1,000 श्लोकः। मरुतां पश्यतां तस्य शिरांसि पतितान्यपि मनो नातिविशश्वास पुनः सन्धानशङ्किनाम्। इदानीं रावणस्य शिरांसि पतितानि, तथापि तत्र विद्यमानाः युद्धं पश्यन्तः देवाः तेषां मनसि काचित् शङ्का आसीत् इति विषयः अत्र कालिदासेन स्पष्टीकृतः वर्तते। मरुतां पश्यतां तस्य शिरांसि पतितानि अपि, वेरी सिंपल, मनः न अतिविशश्वास पुनः सन्धानशङ्किनाम्। किं क्रियापदं? न अतिविशश्वास। वि उपसर्गपूर्वकः श्वस इति धातुः। श्वस इत्युक्ते तु ब्रीद, प्राणने, परन्तु वि उपसर्गस्य उपस्थितौ उपसर्गेण धात्वर्थो बलादन्यत्र नीयते। विश्वसिति इत्युक्ते विश्वासं करोति। देयर आर ओनली 5 धातुस् फॉर विच लट लकार फॉर्म गेट्स अ ह्रस्व इकार इन प्रथम पुरुष एकवचनम। सो विश्वसिति, प्रणीति, swapiti. So these are some of those dhatus where you get an ikara in the lat lakara ekvachana form. Otherwise you don't get an ikara. Janati, there is no ikara. Pathati, there is no ikara. Nrityati, there is no ikara. Only 5 dhatus. So ati vishwasiti ityukte adhika रूपेण विश्वासं करोति। इदं संपूर्णं सत्यम् अस्ति इति विश्वासं करोति इति चिन्तयति। तादृशं न अतिविशश्वास। कः नो चेत् किं न विशश्वास? मनः। अत्र अस्ति मनः न अतिविशश्वास। तस्य, यस्य कस्यापि अग्रे अस्माभिः दृश्यते, तस्य मनः अस्मिन् विषये संपूर्णरूपेण सत्यतां नैव स्व्यकरोत्। कस्मिन् विषये? रावणः इदानीं मृतः अस्ति इति संपूर्णरूपेण विश्वासं तद् न करोत्। कस्य मनः? पश्यतां मरुतां। पश्यतां, दृश पश्य इति धातोः शत्रुप्रत्ययान्तं रूपं षष्ठी बहुवचनस्य। ये राम रावण युद्धं सर्वे अपश्यन्, पश्यतां तेषां मरुतां। मरुत् इत्युक्ते आकाशे ये देवाः भ्रमणं कुर्वन्ति ते मरुतः। मरुतौ पवनामरौ इति अमरकोशे उच्यते। मरुत् शब्दस्य अर्थद्वयं। पवनः इत्युक्ते वायुः, दैट्स वेरी वेल नोन अर्थ, परंतु अमर इत्युक्ते देवः, अमरा निर्जरा देवा। सो देव इत्यस्य समानार्थकः शब्दः अमरः, तस्यैव समानार्थकः शब्दः मरुत् इति। मरुतौ पवनामरौ इति निर्देशः। अतः आकाशे विद्यमानाः ते सर्वे देवाः ये युद्धं पश्यन्तः आसन्, तेषां मनः विश्वासं नैव अकरोत्। किम पश्यताम? व्हाट वर दे सीइंग? तस्य पतितानि शिरांसि। तस्य इत्युक्ते रावणस्य पतितानि, ब्रह्मास्त्रेण शरीरात् पृथक् भूत्वा भूमौ पतितानि शिरांसि, मस्तकानि। रावणस्य पतितानि मस्तकानि दृष्ट्वा अपि देवानां मनांसि रावणः सत्यमेव मृतः इति विश्वासं नैव अकुर्वन्। किमर्थं नैव अकुर्वन्? तेषां मनसि शङ्का आसीत्। पूर्वं तपसः समये रावणेन स्वस्य शिरांसि अर्पितानि आसन्, परन्तु शिवस्य कृपया सः पुनः तानि सर्वाणि मस्तकानि प्राप्तवान्। अत्र पुनः एतादृशं भवेत् वा? एतादृशं भवेत् चेत् किं स्यात् इति शङ्का तेषां मनस्सु आसीत्। अतः तेषाम् इत्युक्ते मरुतां वर्णनं कथं कृतमस्ति? पुनः सन्धान शङ्किनां। पुनः इत्युक्ते पुनरेकवारं, सन्धानं सम उपसर्गपूर्वकात् धा इति धातुः ल्युट् प्रत्ययान्तं रूपमस्ति, टु जॉइन। सन्धिः इति शब्दः अस्मादेव सिद्ध्यति। सो सन्धिः, सन्धानं, ग्रीवया सह
पुनः कंठस्य योजनम, ग्रीवा इत्युक्ते नेक, कंठस्य पुनः तत्र योजनम, संधानं शङ्कते इति शीलमस्य, सः संधानशङ्की देवाः रावणस्य मस्तकानि भूमौ पतितानि दृष्ट्वा अपि एतानि पुनः ग्रीवया सह युक्तानि भविष्यन्ति वा इति अचिन्तयन्, अतः तेषां मनांसि रावणः इदानीं सत्यमेव मृतः इति सम्पूर्णरूपेण नैव व्यश्वसन् इति अत्र आशयः वर्तते। अन्वयः, तस्य पतितानि शिरांसि पश्यताम् अपि पुनः संधानशङ्किनां मरुतां मनः न अतिविशश्वास। रामस्य बाणेन रावणस्य मस्तकानि भूमौ पतितानि इति पश्यन्तः देवाः एतानि मस्तकानि पुनः ग्रीवया सह युञ्जन्ति वा इति शङ्कया रावणः मृतः इति नैव व्यश्वसन्। पुस्तके दत्तः अर्थः, रामेण पातितानि रावणस्य शिरांसि पुनः स्वस्वग्रीवासन्धानं प्राप्नुयुः इति सन्दिहानानां देवानां मनः रावणवधे विस्रम्भं न प्राप। विस्रम्भम् इत्युक्ते विश्वासं न प्राप इति आशयः।